प्रधानमंत्री नरेंद्र मोदी अद्य महाराष्ट्र यात्राक्रमे सोलापुरे प्रायः 200 कोटि रूप्यकाणाम् अष्टामृत परियोजनानां शिलान्यासं कुर्यात्। प्रधानमन्त्रिणा तावत् 90 सहस्राधिकानि गृहाणि अपि जनेभ्यः समर्पयेत्। प्रधानमंत्री नरेंद्र मोदी स्वकीये कर्नाटक यात्राक्रमे बेंगलुरु नगरे नूतनस्य अत्याधुनिकस्य बोइंग इंडिया इंजीनियरिंग एंड टेक्नोलॉजी सेंटर इत्याख्यस्य परिसरस्य उद्घाटनं कुर्यात्। सहैव तमिलनाडु राज्यस्य चेन्नई नगरे खेलो इंडिया यूथ गेम्स इत्यत्रापि असौ भागं गृह्णीयात्। प्रधानमंत्री डीडी पोधिगै इत्येतां दूरदर्शनवाहिनीं डीडी तमिल इत्येवं रूपेण प्रवर्तयेत्। देशे प्रसारणक्षेत्रं दृढयितुं 50-200 कोटि रूप्यकाणां परियोजनानां शिलान्यासेन सह शुभारम्भमपि कुर्यात् प्रधानमंत्री। अयोध्यायां श्रीराम मंदिरे अद्य अग्निकुंड स्थापनायाः कार्यक्रमः। गर्भगृहात् भगवतः रामस्य विग्रहस्य प्रथमदर्शनं तावदाप्तम्। मुख्यमंत्री योगी आदित्यनाथः प्राणप्रतिष्ठा समारोह कार्यक्रमस्य सन्नद्धताम् अद्य निरीक्षेत। युगांडा देशे अद्य प्रभृति NAM इत्यस्य 19वीये सम्मेलने प्रतिभागं कुर्यात् भारतीय विदेश मंत्री डॉक्टर एस जयशंकरः। सम्मेलनात् पृथक् डॉक्टर एस जयशंकरः मालदीव, कीनिया, मिस्र, बेलारूस, अंगोला इत्येतेषां विदेशमन्त्रिभिः सह तदीयमेलनमपि। केंद्रीय गृह सहकारिता मंत्री अमित शाह अद्य शिलांग नगरे पूर्वोत्तर परिषदः एकसप्तति उपवेशनस्य कुर्यात् अध्यक्षताम्। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य प्रभृति महाराष्ट्र, कर्नाटक, तमिलनाडु राज्यानां यात्रां कुर्यात्। सोलापुरे प्रधानमंत्री प्रायः 200 कोटि रूप्यकाणाम् अष्टामृत परियोजनानां शिलान्यासं कुर्यात्। प्रधानमंत्री महाराष्ट्रे PMAY अर्बन इत्यस्य अंतर्गत निर्मितानि 90 सहस्राधिकानि गृहाणि समर्पयेत्। एतदतिरिक्तं सोलापुरे हाउसिंग सोसाइटी इत्यस्य अपि 15,000 गृहाणि अपि असौ समर्पयेत्। प्रधानमंत्री महाराष्ट्रे 10,000 लाभार्थिभ्यः PM स्वनिधि इत्यस्य प्रथम-द्वितीयांशयोः वितरणमपि समारभेत। तदनन्तरम् असौ बेंगलुरु नगरे नूतनस्य अत्याधुनिकस्य बोइंग इंडिया इंजीनियरिंग एंड टेक्नोलॉजी सेंटर इत्याख्यस्य परिसरस्य उद्घाटनमपि कुर्यात्। 16,000 कोटि रूप्यकाणां निवेशनेन निर्मितः एषः 33 प्रहल क्षेत्रीय परिसरयुतः परिसरः संयुक्तराज्य देशात् बहिः बोइंग इत्यस्य समवायस्य बृहत्तमः निवेशः अस्ति। प्रधानमंत्री बोइंग सुकन्या कार्यक्रमस्य अपि आरम्भः तेन क्रियेत। तावत् एतस्य उद्देश्यं देशस्य वर्धमान विमानक्षेत्रे देशस्य बालिकानाम् अधिकाधिकप्रवेशनाय समर्थनप्रदानमस्ति। सायंकाले तमिलनाडु राज्यस्य चेन्नई नगरे खेलो इंडिया यूथ गेम्स इत्यस्य उद्घाटन समारोहे प्रधानमंत्री भागं गृह्णीयात्। एते क्रीडा कार्यक्रमाः जनवरी मासस्य 19 दिनाङ्कात् 31 दिनाङ्कपर्यन्तं चेन्नई, मदुरै, त्रिची, कोयम्बटूर नगरेषु आयोजिताः भविष्यन्ति। उद्घाटन समारोहे प्रधानमंत्री प्रसारणक्षेत्रेण सम्बद्धानां प्रायः 250 कोटि रूप्यकाणां परियोजनानाम् उद्घाटनेन सह आधारशिलामपि स्थापयिष्यति। रामविग्रहस्य प्राणप्रतिष्ठा कार्यक्रमः जनवरी मासस्य 22 दिनाङ्के अयोध्यानगरे आचर्येत इति सुविदितमेव। तावद् यथा तिथिः समीपम् आगच्छति तथा तथा जनानां मध्ये उत्साहः अपि वर्धमानः अस्ति। अस्य कार्यक्रमस्य भव्यतां निध्याय विविधप्रकारकाः कार्यक्रमाः आयोज्यमानाः सन्ति। प्राणप्रतिष्ठा कार्यक्रमात् पूर्वम् अयोध्यायां सर्वधर्म सांस्कृतिक कार्यक्रमाणाम् आयोजनानि विधीयमानानि सन्ति। अयोध्यायाः महिलाः अपि तावत् अस्मिन् महनीये कार्यक्रमे स्वसहभागितां सुनिश्चित्य सरयू नद्याः कलशयात्रामपि आरब्धवत्यः।
अयोध्यायां श्रीरामजन्मभूमौ भगवतः श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठामालक्ष्य सर्वत्र उत्साहः अस्ति। एतदवसरे अयोध्यायां निःशुल्क गुरुकुलीय महाविद्यालये तत्रत्येन आचार्येण सह अस्माकं सहयोगी गविश द्विवेदी सम्भाषितवान्। कस्यापि मन्दिरस्य प्राणप्रतिष्ठायां वस्तुतः संस्कृतभाषायाः महत्त्वं तु अस्ति एव। अत्र वस्तुतः संस्कृतस्य किं प्रामुख्यम् अस्ति, कृपया वदतु। पश्यतु तावत् कस्मिन्नपि सांस्कृतिककार्यक्रमे किं वा धार्मिककार्यक्रमे सर्वप्रथमं संस्कृतस्यैव प्रामुख्यं भवति। यतोहि पश्यतु तावत् अस्यां प्राणप्रतिष्ठायां पश्यतु भवान्, सर्वमपि कार्यं यावत् जातं प्रतिष्ठायाः कार्यं वर्तते सर्वं संस्कृतमाध्यमेनैव भविष्यति। यतोहि संस्कृतभाषा एतत् अपि कथितुं शक्यते भगवतः प्राक्, भगवतः अनन्तरं, भगवत् समये अपि वर्तते। त्रिकालेषु इयं भाषा ऋता, सत्या, सत्यनेत्रा च वर्तते। त्रैकालिकी सत्ता अस्ति। त्रैकालिकी सत्या इयं भाषा वर्तते। अनया एव भाषया भगवतः प्राणप्रतिष्ठा, भगवतस्य अर्चनं, भगवतस्य प्रचार प्रसारं सर्वं केवलं तु केवलं संस्कृतमाध्यमेनैव भवति, भविष्यति, अग्रे अपि भविता। अस्तु, धन्यवादः आचार्य अस्माभिः सह संवादाय। प्रधानमंत्री नरेंद्र मोदी ह्यः श्रीराम जन्मभूमि मन्दिरे स्मारक प्रवेशचिटिकायाः अविश्वे भगवतः रामस्य चिटिकानां सङ्कलनं ख्यापितवान्। एतासां चिटिकानाम् आकृतौ भगवतः राममन्दिरस्य श्लोकाः, मङ्गलभवन अमङ्गलहारी, सूर्य सरयू नदी इत्यादयः सन्ति। राममन्दिर प्राणप्रतिष्ठा कार्यक्रमात् पूर्वम् अयोध्यायाः सुरक्षा वर्धिता सन्ति। अयोध्यानगर्याः लता मंगेशकर चौक इत्यत्र उत्तरप्रदेशस्य आतङ्कविरोधिदलस्य वीरभटाः नियुक्ताः सन्ति। जनवरी मासस्य 22 दिनाङ्के आयोजयिष्यमाणम् अभिषेकसमारोहं ध्यात्वा नगरे सुरक्षास्तरः अधिकदृढः क्रियमाणः अस्ति, येन सुरक्षायां त्रुटिः न कथमपि भवेत्। अयोध्यायां भगवतः श्रीरामस्य प्राणप्रतिष्ठा कार्यक्रमात् पूर्वं सर्वसज्जाः सम्पन्नाः सन्ति। राममन्दिरस्य उद्घाटनसमारोहात् पूर्वं सुरक्षास्तरस्य समुचितपरीक्षणार्थं कृत्रिमाभ्यासः विशेषः अयोध्यायाम् आयोजितः भविष्यति इति ध्येयास्पदम्। शिक्षामन्त्रालयेन सम्पूर्णदेशस्य शिक्षणसंस्थाभ्यः दिङ्निर्देशाः ख्यापिताः। एतदन्तर्गतम् अधुना शिक्षणसंस्थासु 16 वर्षदेशीयानां ततोधिकानां चैव छात्राः नामाङ्कनं कर्तुं शक्नुवन्ति, अथ च भ्रामकवचनेषु प्रतिबन्धः अस्ति। दिङ्निर्देशानुसारं काचिदपि शिक्षणसंस्था स्नातककक्षातः योग्यतावन्तान् शिक्षकान् नियुक्त न करिष्यन्ति। छात्राणां नामाङ्कनं केवलं 12 कक्षायाः परीक्षणानन्तरम् एव शक्यते। शिक्षणसंस्थानां वेबफलकं भविष्यति, यत्र प्रशिक्षकाणां शैक्षिकयोग्यता, पाठ्यक्रमः, अवधिः, छात्रावाससुविधाः इत्येतेषां सुविधानां सम्पूर्णशुल्कविवरणं भविष्यति। भाजपादलस्य केरलराज्यप्रभारी प्रकाश जावडेकरः आगामिषु लोकसभानिर्वाचने केरलराज्ये 5 आसनानि जेतुम् आशां प्रकटितवान्। तेन सममेव उक्तं यत् प्रधानमन्त्री मोदी तृतीयवारं विजित्य पुनरपि प्रधानमन्त्री भविष्यति। These elections, Kerala will see completely no new political map, and BJP will win at least 5 parliament seats. This is the first time that people also have realized. In 2019, they thought that Rahul Gandhi will become Prime Minister.
But you ask anybody in Kerala now, who will be the Prime Minister in 2024 elections? Answer is very clear. Prime Minister Modi will have hat-trick and will come as Prime Minister again. संयुक्त राज्य अमेरिका देशः हूती इत्येतं समूहं वैश्विकातङ्की संघटनरूपेण विशेषतः निर्दिष्ट वैश्विकातङ्कीनां सूच्यां च समाविष्टवान् अस्ति। 21-2000 फेब्रुवरी मासे विशेषरूपेण निर्दिष्टानां वैश्विकातङ्कवादीनां सूचितः हूती इत्येष समूहः एतदर्थं निष्कासितः आसीत् यतः मानवीय दुःखद घटनाक्रमे संघर्षरतेभ्यः यमनदेशस्य नागरिकेभ्यः आवश्यकसहायतायाः आपूर्तिः सम्यक् रीत्या भवेदिति। किन्तु अधुना लालसागर इत्यत्र हूती विद्रोहिणः निरन्तरम् आक्रमणानि कुर्वन्तः सन्ति। अतः तस्याः सूच्याः एष समूहः पुनः निष्कासितः अस्ति। विशेषरूपेण निर्दिष्टानां वैश्विकातङ्कवादीनां सूच्यां तदीयसमावेशस्य निर्णयः जातः। एतेन हूती इत्यस्य वैश्विकातङ्की संघटनस्य जगति कस्याश्चिदपि सम्पत्तेः निग्रहणमार्गः उद्घटितः भवेत्। जर्मनी देशे प्रचंड हिमपात वृष्टिभ्यां शतशः विमानानि रेलयानानि च निरस्तानि सन्ति। जर्मनी देशस्य दक्षिणपश्चिमक्षेत्रयोः अधिकांशेषु भागेषु प्रचंड हिमपातेन हिमवृष्ट्या च सामान्यजीवनं बाधितं जातम्। शीतलहरी निहारयोः कारणात् समतलस्थलेषु सामान्यं जनजीवनं बाधितमस्ति। तावत् पर्वतीयक्षेत्रेषु शीतर्तोः प्रथमः हिमपातः अभवत्। केदारनाथधाम परितः प्रकृष्टः हिमपातः संवृत्तः। अतः एतत् सम्पूर्णक्षेत्रमेव हिमेन घनाच्छादितं दृष्टिङ्गतम्। इतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।